अथ नवमोऽध्यायः। पुरुषस्य स्त्रियाश्चैव धर्मे वर्त्मनि तिष्ठतोः संयोगे विप्रयोगे च धर्मान् वक्ष्यामि शाश्वतान्। अस्वतन्त्राः स्त्रियः कार्याः पुरुषैः स्वैर्दिवानिशम् विषयेषु च सज्जन्त्यः संस्थाप्य आत्मनो वशे। पिता रक्षति कौमारे भर्ता रक्षति यौवने रक्षन्ति स्थविरे पुत्राः न स्त्री स्वातन्त्र्यमर्हति। काले दाता पिता वाच्यो वाच्याश्चानुपयन् पतिः मृते भर्तरि पुत्रस्तु वाच्यो मातुररक्षिता। सूक्ष्मेभ्योऽपि प्रसंगेभ्यः स्त्रियो रक्ष्या विशेषतः द्वयोर्हि कुलयोः शोकम् आवहेयुररक्षिताः। फर्स्ट टू फिफ्थ श्लोक ऑफ 9th अध्याय मनुस्मृति। भार्यायां रक्ष्यमाणायां प्रजा भवति रक्षिता प्रजायां रक्ष्यमाणायाम् आत्मा भवति रक्षितः। इमं हि सर्ववर्णानां पश्यन्तो धर्ममुत्तमम् यतन्ते रक्षितुं भार्यां भर्तारो दुर्बला अपि। स्वां प्रसूतिं चरित्रं च कुलमात्मानमेव च स्वं च धर्मं प्रयत्नेन जायां रक्षन् हि रक्षति। पतिर्भार्यां सम्प्रविश्य गर्भो भूत्वेह जायते जायायास्तद्धि जायात्वं यदस्यां जायते पुनः। यादृशं भजते हि स्त्री सुतं सूते तथाविधम् तस्मात् प्रजा विशुद्ध्यर्थं स्त्रियं रक्षेत् प्रयत्नतः। न कश्चिद्योषितः शक्तः प्रसह्य परिरक्षितुम् एतैरुपाययोगैस्तु शक्यास्ताः परिरक्षितुम्। 6th to 10th श्लोक of 9th अध्याय मनुस्मृति। अर्थस्य संग्रहे चैनां व्यये चैव नियोजयेत् शौचे धर्मेन्न पत्यांच पारिणाह्यस्य चेक्षणे। अरक्षिता गृहे रुद्धाः पुरुषैराप्तकारिभिः आत्मानमात्मना यास्तु रक्षेयुस्ताः सुरक्षिताः। पानं दुर्जनसंसर्गः पत्या च विरहोटनं स्वप्नोऽन्यगेहवासश्च नारी सन्दूषणानि षट्। नैतारूपं परीक्षन्ते नासां वयसि संस्थितिः सुरूपं वा विरूपं वा पुमानित्येव भुञ्जते। पौंश्चल्याच्चलचित्ताच्च नैस्नेह्याच्च स्वभावतः रक्षिता यत्नतोऽपीह भर्तुर्श्वेता विकुर्वते। 11th to 15th श्लोक of 9th अध्याय मनुस्मृति। एवं स्वभावं ज्ञात्वा सां प्रजापतिनिसर्गजं परमं यत्नमातिष्ठेत् पुरुषो रक्षणं प्रति। शय्यासनमलङ्कारं कामं क्रोधमनार्जवं द्रोहभावं कुचर्याञ्च स्त्रीभ्यो मनुरकल्पयत्। नास्ति स्त्रीणां क्रियामन्त्रैः इति धर्म्ये व्यवस्थितिः। निरिन्द्रिया ह्यमन्त्राश्च स्त्रियो नृतमिति स्थितिः। तथा च श्रुतयो बह्व्यो निगीता निगमेष्वपि स्वालक्षण्यपरीक्षार्थं तासां शृणुत निष्कृतिः। यन्मे माता प्रलुलुभे विचरन्त्यपतिव्रता तन्मे रेतः
पिता वृक्ताम् इत्यस्यैतन्निदर्शनम्. 16th to 20th श्लोका of 9th अध्याय मनुस्मृति. ध्यायत्यनिष्टं यत्किञ्चित् पाणिग्राहस्य चेतसा तस्यैष व्यभिचारस्य निह्नवः सम्यगुच्यते. यादृग्गुणेन भर्त्रा स्त्री संयुज्येत यथाविधि तादृग्गुणा सा भवति समुद्रेणेव निम्नगा. अक्षमालावसिष्ठेन संयुक्ता धमयोनिजा शार्ङ्गी मन्दपालेन जगामाभ्यर्हणीयताम्. एताश्चान्याश्च लोकेऽस्मिन् न प्रकृष्टप्रसूतयः उत्कृष्टं योषितः प्राप्ताः स्वैर्भर्तृगुणैः शुभैः. एषोदिता लोकयात्रा नित्यं स्त्रीपुंसयोः शुभा. प्रत्येह च सुखोदर्कान् प्रजाधर्मान् निबोधत. 21st to 25th श्लोका of 9th अध्याय मनुस्मृति. प्रजनार्थं महाभागाः पूजार्हा गृहदीप्तयः स्त्रियः श्रियश्च गेहेषु न विशेषोऽस्ति कश्चन. उत्पादनमपत्यस्य जातस्य परिपालनम् प्रत्यहं लोकयात्रायाः प्रत्यक्षं स्त्रीनिबन्धनम्. अपत्यं धर्मकार्याणि शुश्रूषारतिरुत्तमा दाराधीनस्तथा स्वर्गः पितॄणामात्मनश्चः. पतियानाभिचरति मनोवाग्देह संयता सा भर्तृलोकानाप्नोति सद्भिः साध्वीति चोच्यते. व्यभिचारात्तु भर्तुस्त्री लोके प्राप्नोति निन्द्यताम् शृगालयोनिञ्चाप्नोति पापरोगैश्च पीड्यते. 26th to 30th श्लोका of 9th अध्याय मनुस्मृति. पुत्रं प्रत्युदितं सद्भिः पूर्वजैश्च महर्षिभिः विश्वजन्यमिमं पुण्यम् उपन्यासन्निबोधत. भर्तुः पुत्रं विजानन्ति श्रुतिद्वैधन्तु भर्तरि. आहुरुत्पादकं केचित् अपरे क्षेत्रिणं विदुः क्षेत्रभूता स्मृता नारी बीजभूतः स्मृतः पुमान्. क्षेत्रबीजसमायोगात् सम्भवः सर्वदेहिनां विशिष्टं कुत्रचिद् बीजं स्त्रीयोनिस्त्वेव कुत्रचित्. उभयं तु समं यत्र सा प्रसूतिः प्रशस्यते. बीजस्य चैव योन्याश्च बीजमुत्कृष्टमुच्यते. सर्वभूतप्रसूतिर्हि बीजलक्षणलक्षिता. 31st to 35th श्लोका of 9th अध्याय मनुस्मृति. यादृशन्तुप्यते बीजं क्षेत्रे कालोपपादिते तादृग्रोहति तत्तस्मिन् बीजं स्वैर्व्यञ्जितं गुणैः. इयं भूमिर्हि भूतानां शाश्वती योनिरुच्यते. न च योनिगुणां कांश्चित् बीजं पुष्यति पुष्टिसु. भूमावप्येककेदारे कालोक्तानि कृषीबलैः नानारूपाणि जायन्ते बीजानीह स्वभावतः. व्रीहयः शालयो मुद्गाः तिलामाशास्तथा यवाः यथा बीजं प्ररोहन्ति लशुनानीक्षवस्तथा. अन्यदुक्तं जातमन्यत् इत्येकन्नोपपद्यते.
उप्यते यद्धि यद्बीजं तत्तदेव प्ररोहति. 36 to 48 श्लोक of 9th अध्याय. तत्प्राज्ञेन विनीतेन ज्ञानविज्ञानवेदिना आयुष्कामेन वक्तव्यं न जातु परयोषिति. अत्र गाथा वायुगीताः कीर्तयन्ति पुराविदः यथा बीजन्न वक्तव्यं पुंसा परपरिग्रहे नश्यतीषुर्यथा विद्धः के विद्धमनुविध्यतः तथा नश्यति वै क्षिप्रं बीजं परपरिग्रहे. पृथोरपीमां पृथिवीं भार्यां पूर्वविदो विदुः स्थाणुच्छेदस्य केदारम् आहुष्यल्यवतो मृगम्. एतावानेव पुरुषो यज्जायात्मा प्रजेतिह विप्राः प्राहुस्तथा चैतद् यो भर्ता सा स्मृतांगना. 41st to 45th श्लोक of 9th अध्याय मनुस्मृति. न निष्क्रय विसर्गाभ्यां भर्तुर्भार्या विमुच्यते एवं धर्मं विजानीमः प्राक्प्रजापति निर्मितं. सकृदंशो निपतति सकृत्कन्या प्रदीयते सकृदाह ददानीति त्रीण्येतानि सतां सकृत्. यथा गोष्वोष्ट्रदासीषु महिष्यजाविकासु च नोत्पादकः प्रजाभागी तथैवान्याङ्गनास्वपि. ये क्षेत्रिणो बीजवन्तः परक्षेत्रप्रवापिणः ते वै सस्यस्य जातस्य न लभन्ते फलं क्वचित्. यदन्यगोषु वृषभो वत्सानां जनयेच्छतं गोमिनामेव ते वत्सा मोघं स्कन्दितमार्षभम्. 46 to 58 श्लोक of 9th अध्याय मनुस्मृति. तथैवाक्षेत्रिणो बीजं परक्षेत्रप्रवापिणः कुर्वन्ति क्षेत्रिणामर्थं न बीजी लभते फलम्. फलं त्वनभिसन्धाय क्षेत्रिणां बीजिनां तथा प्रत्यक्षं क्षेत्रिणामर्थो बीजाद्यो निर्गरीयसी. क्रियाभ्युपगमात्वेतत् बीजार्थं यत् प्रदीयते तस्येह भागिनौ दृष्टौ बीजी क्षेत्रिक एव च. ओघवाताः कृतं बीजं यस्य क्षेत्रे प्ररोहति क्षेत्रिकस्यैव तद्बीजं न वक्ता लभते फलम्. एष धर्मो गवाश्वस्य दास्युष्ट्राजाविकस्य च विहङ्गमहिषाणां च विज्ञेयः प्रसवं प्रति. 51st to 55th श्लोक of 9th अध्याय मनुस्मृति. एतद्वःसारफल्गुत्वं बीजयोन्योः प्रकीर्तितम् अतः परं प्रवक्ष्यामि योषितां धर्ममापदि. भ्रातुर्ज्येष्ठस्य भार्याया गुरुपत्न्यनुजस्य सा यवीयसस्तु या भार्या स्नुषा ज्येष्ठस्य सा स्मृता. ज्येष्ठो यवीयसो भार्यां यवीयान्वाग्रजस्त्रियं पतितौ भवतो गत्वा नियुक्तावप्यनापदि.
देवराद्वा सपिण्डाद्वा स्त्रिया सम्यङ् नियुक्तया प्रजेप्सिताधिगन्तव्या सन्तानस्य परीक्षये विधवायां नियुक्तस्तु घृताक्तो वाग्यतो निज एकमुत्पादयेत् पुत्रं न द्वितीयं कथञ्चन 56 to 60th श्लोका of 9th अध्याय मनुस्मृति द्वितीयमेके प्रजनं मन्यन्ते स्त्रीषु तद्विदः अनिर्वृतं नियोगार्थं पश्यन्तो धर्मतस्तयोः विधवायां नियोगार्थे निवृत्ते तु यथाविधि गुरुवच्च स्नुषावच्च वर्तेयातां परस्परं नियुक्तौ यौ विधिं हित्वा वर्तेयातां तु कामतः तावुभौ पतितौ स्यातां स्नुषागगुरुतल्पगौ नान्यस्मिन् विधवा नारी नियोक्तव्या द्विजातिभिः अन्यस्मिन् हि नियुञ्जानां धर्मं हन्युः सनातनम् नोद्वाहिकेषु मन्त्रेषु नियोगः कीर्त्यते क्वचित् न विवाहविधावुक्तं विधवा वेदनं पुनः 61st to 65th श्लोका of 9th अध्याय मनुस्मृति अयं द्विजैर्हि विद्वद्भिः पशुधर्मो विगर्हितः मनुष्याणामपि प्रोक्तो वेनैराज्यं प्रशासति समहीमखिलां भुञ्जन् राजर्षि प्रवरः पुरा वर्णानां संकरं चक्रे कामोपहत चेतनः ततः प्रभृतियो मोहात् प्रमीतपतिकां स्त्रियं नियोजयत्यपत्यार्थं तं विगर्हन्ति साधवः यस्यां म्रियेत कन्याया वाचा सत्ये कृते पतिः तामनेन विधानेन निजो विन्देत देवरः यथा विद्यदिगम्यैनां शुक्लवस्त्रां शुचिव्रतां मिथो भजेता प्रसवात् सकृत्सकृद्रुतावृतौ 66 to 70th श्लोका of 9th अध्याय न दत्त्वा कस्यचित् कन्या पुनर्दद्याद्विचक्षणः दत्त्वा पुनः प्रयच्छन् हि प्राप्नोति पुरुषानृतं विधिवत् प्रतिगृह्यापि त्यजेत् कन्यां विगर्हितां व्याधितां विप्रदुष्टां वा छद्मना चोपपादितां यस्तु दोषवतीं कन्याम् अनाख्यायोपपादयेत् तस्य तद्वितथं कुर्यात् कन्यादातुर्दुरात्मनः विधाय वृत्तिं भार्यायाः प्रवसेत् कार्यवान्नरः अवृत्तिकर्षिता हि स्त्री प्रदुष्ये स्थितिमत्यपि विधाय प्रोषिते वृत्तिं जीवेन्नियममास्थिता प्रोषिते त्वविधायैव जीवेच्छिल्पैरगर्हितैः 71st to 75th श्लोका of 9th अध्याय मनुस्मृति प्रोषितो धर्मकार्यार्थं प्रतीक्ष्योष्टौ नरः समाः विद्यार्थं षट्यशोऽर्थं वा
कामार्थं त्रींस्तु वत्सरान् संवत्सरं प्रतीक्षेत द्विषन्तीं योषितं पतिः ऊर्ध्वं संवत्सरात्वेनां दायं हृत्वा न संवसेत् अतिक्रामेत् प्रमत्तं या मत्तं रोगार्तमेव वा सात्रीन्मासान् परित्याज्या विभूषणपरिच्छदा उन्मत्तं पतितं क्लीबम् अबीजं पापरोगिणं न त्यागोऽस्ति द्विषन्त्याश्च न च दायापवर्तनम् मध्यपासाधुवृत्ता च प्रतिकूला च या भवेत् व्याधिता वाधिवेत्तव्या हिंस्रार्थाग्नी च सर्वदा 76 to 88 श्लोका of 9th अध्याय मनुस्मृति वन्ध्याष्टमेधिवेद्याब्दे दशमे तु मृतप्रजा एकादशे स्त्रीजननी सद्यस्त्वप्रियवादिनी या रोगिणी स्यात्तु हिता सम्पन्ना चैव शीलतः सानुज्ञाप्याधिवेत्तव्या नावमान्या च कर्हिचित् अधिविन्ना तु या नारी निर्गच्छेदृषिता गृहात् सा सद्यः सन्निरोद्धव्या त्याज्या वा कुलसन्निधौ प्रतिषिद्धापि चेद्या तु मध्यमभ्युदयेष्वपि प्रेक्षा समाजं गच्छेद्वा सा दण्ड्या कृष्णलानिषट् यदि स्वाश्चापराश्चैव विन्देरन्योषितो द्विजाः तासां वर्णक्रमेण स्यात् ज्येष्ठ्यं पूजा च वेश्म च 81st to 85th श्लोका of 9th अध्याय मनुस्मृति भर्तुशरीरशुश्रूषां धर्मकार्यं च नैत्यकम् स्वाचैव कुर्यात् सर्वेषां नास्वजातिः कथञ्चन यस्तु तत्कारयेन्मोहात् स जात्या स्थितयान्यया यथा ब्राह्मणचाण्डालः पूर्वदृष्टस्तथैव सः उत्कृष्टायाभिरूपाय वराय सदृशाय च अप्राप्तामपि तान् तस्मै कन्यान् दद्याद्यथाविधि प्रयच्छेन्नग्निकां कन्यां ऋतुकालभयान्वितः ऋतुमत्यां हि तिष्ठन्त्यां येनो दातारमृच्छति काममामरणात् तिष्ठेत् गृहे कन्यर्तुमत्यपि न चैवैनां प्रयच्छेत्तु गुणहीनाय कर्हिचित् 3 वर्षाण्युदीक्षेत कुमार्य ऋतुमती सती ऊर्ध्वन्तु कालादेतस्मात् विन्देत सदृशं पतिम् 86 to 90th श्लोका of 9th अध्याय मनुस्मृति आदीयमाना भर्तारम् अधिगच्छेद्यदि स्वयं नैनः किञ्चिदवाप्नोति न चयं साधिगच्छति अलङ्कारं नाददीत पित्र्यं कन्या स्वयंवरा मातृकं भ्रातृदत्तं वा स्तेना स्याद्यदि तं हरेत् पित्रेण दद्याच्छुल्कं तु कन्यां ऋतुमतीं हरन् स हि स्वाम्यादतिक्रामेत् ऋतूनां प्रतिरोधनात् 30 वर्षोद्वहेत् कन्यां हृद्यां 12 वार्षिकीं 3 वर्षां वा धर्मे सीदति सत्वरः देवदत्त
त्यक्तां पतिर्भार्यां विन्दते नेच्छयात्मनः तां साध्वीं बिभ्रूयान् नित्यं देवानां प्रियमाचरन् 91st to 95th श्लोका of 9th अध्याय मनुस्मृति प्रजनार्थं स्त्रियः सृष्टाः संतानार्थं च मानवाः तस्मात् साधारणो धर्मः श्रुतौ पत्न्या सहोदितः कन्यायां दत्तशुल्कायां म्रियेत यदि शुल्कदः देवराय प्रदातव्या यदि कन्यानुमन्यते आददीत न शूद्रोऽपि शुल्कं दुहितरं ददत् शुल्कं हि गृह्णन् कुरुते छन्नं दुहितृविक्रयम् एतत्तु न परे चक्रुः नापरे जातु साधवः यदन्यस्य प्रतिज्ञाय पुनरन्यस्य दीयते नानुशुश्रुमजात्वेतत् पूर्वेष्वपि हि जन्मसु शुल्कसंज्ञेन मूल्येन छन्नं दुहितृविक्रयम् 96 to 100 श्लोका of 9th अध्याय अन्योन्यस्याव्यभिचारो भवेदामरणान्तिकः एष धर्मः समासेन ज्ञेयस्त्रीपुंसयोः परः तथा नित्ययते यातां स्त्रीपुंसौ तु कृतक्रियौ यथा नाभिचरेतान्तौ वियुक्ता वितरेतरम् एष स्त्रीपुंसयोरुक्तो धर्मो वोरतिसंहितः आपद्यपत्यप्राप्तिश्च दायभागन्निबोधत ऊर्ध्वं पितुश्च मातुश्च समेत्य भ्रातरः समम् भजेरन् पैतृकं रिक्थम् अनीशास्ते हि जीवतोः ज्येष्ठ एव तु गृह्णीयात् पित्र्यं धनमशेषतः शेषास्तमुपजीवेयुः यथैव पितरं तथा 101st to 105th श्लोका of 9th अध्याय मनुस्मृति ज्येष्ठेन जातमात्रेण पुत्री भवति मानवः पितॄणामनृणश्चैव स तस्मात् सर्वमर्हति यस्मिन् ऋणं सन्नयति येन चानन्त्यमश्नुते स एव धर्मजः पुत्रः कामजानितरान् विदुः पितेव पालयेत् पुत्रान् ज्येष्ठो भ्रातॄन् यवीयसः पुत्रवच्चापि वर्तेरन् ज्येष्ठे भ्रातरि धर्मतः ज्येष्ठः कुलं वर्धयति विनाशयति वा पुनः ज्येष्ठः पूज्यतमो लोके ज्येष्ठः सद्भिरगर्हितः यो ज्येष्ठो ज्येष्ठवृत्तिः स्यात् मातेव स पितेव सः अज्येष्ठवृत्तिर्यस्तु स्यात् स सम्पूज्यस्तु बन्धुवत् 106 to 110 श्लोका of 9th अध्याय एवं सहवसेयुर्वा पृथग्वा धर्मकाम्यया पृथग्विवर्धते धर्मः तस्माद् धर्म्या पृथक्क्रिया ज्येष्ठस्य विंश उद्धारः सर्वद्रव्याच्च यद्वरं ततोर्धं मध्यमस्य स्यात् तुरीयन्तु यवीयसः ज्येष्ठश्चैव कनिष्ठश्च संहरेतां यथोदितम् येन्ये ज्येष्ठकनिष्ठाभ्यां तेषां स्यान्मध्यमं धनम् सर्वेषां धनजातानाम् आददीताग्र्यमग्रजः यच्च सातिशयं किञ्चित् दशतश्चाप्नुयाद्वरम्
उद्धारो न दशस्वस्ति सम्पन्नानां स्वकर्मसु यत्किञ्चिदेव देयन्तु ज्यायसे मानवर्धनम्. 111 to 115 श्लोक of 9th अध्याय मनुस्मृति. एवं समुद्धृतोद्धारे समानंशान् प्रकल्पयेत् उद्धारेऽनुद्धृते त्वेषाम् इयं स्यादंशकल्पना. एकाधिकं हरे ज्येष्ठः पुत्रोऽध्यर्धं ततोऽनुजः अंशमंशं यवीयांस इति धर्मो व्यवस्थितः. स्वेभ्योंशेभ्यस्तु कन्याभ्यः प्रददुर्भ्रातरः पृथक् स्वात्स्वादंशाच्चतुर्भागं पतितास्युरदित्सवः. अजाविकं सैकशफं न जातु विषमं भजेत् अजाविकं तु विषमं ज्येष्ठस्यैव विधीयते. यवीयान् ज्येष्ठभार्यायां पुत्रमुत्पादयेद्यदि समस्तत्र विभागः स्यात् इति धर्मो व्यवस्थितः. 116 to 120 श्लोक of 9th अध्याय मनुस्मृति. उपसर्जनं प्रधानस्य धर्मतो नोपपद्यते पिता प्रधानं प्रजने तस्माद्धर्मेण तं भजेत्. पुत्रः कनिष्ठो ज्येष्ठायां कनिष्ठायां च पूर्वजः कथं तत्र विभागः स्यात् इति चेत् संशयो भवेत्. एकं वृषभमुद्धारं संहरेत स पूर्वजः ततोपरे ज्येष्ठवृषाः तदूनानां स्वमातृतः. ज्येष्ठस्तु जातो ज्येष्ठायां हरेद्वृषभषोडशाः ततः स्वमातृतः शेषा भजेरन्निति धारणा. सदृशस्त्रीषु जातानां पुत्राणामविशेषतः न मातृतो ज्यैष्ठ्यमस्ति जन्मतो ज्यैष्ठ्यमुच्यते. 121 to 125 श्लोक of 9th अध्याय मनुस्मृति. जन्म ज्येष्ठेन चाह्वानं स्वब्रह्मण्या स्वपि स्मृतं यमयोश्चैव गर्भेषु जन्मतो ज्येष्ठता स्मृता. अपुत्रोऽनेन विधिना सुतां कुर्वीत पुत्रिकां यदपत्यं भवेदस्यां तन्मम स्यात् स्वधारकम्. उभ्रातृकां प्रदास्यामि तुभ्यं कन्यामलङ्कृताम् अस्यां यो जायते पुत्रः स मे पुत्रो भवेदिति. अनेन तु विधानेन पुरा चक्रेथ पुत्रिकाः विवृद्ध्यर्थं स्ववंशस्य स्वयं दक्षः प्रजापतिः. ददौ सदशधर्माय कश्यपाय 13 सोमाय राज्ञे सत्कृत्य प्रीतात्मा 27. यथैवात्मा तथा पुत्रः पुत्रेण दुहिता समाम् तस्यामात्मनि तिष्ठन्त्यां कथमन्यो धनं हरेत्. 126 to 130 श्लोक of 9th अध्याय मनुस्मृति. मातुस्तु यौतकं यत्स्यात् कुमारी भाग एव सः दौहित्र एव च हरेत् अपुत्रस्याखिलं धनम्. दौहित्रो ह्यखिलं रिक्थम् अपुत्रस्य पितुर्हरेत् स एव दद्याद्वौ पिण्डौ पित्रे मातामहाय च. पौत्रदौहित्रयोर्लोके न विशेषोऽस्ति धर्मतः तयोर्हि माता पितरौ सम्भूतौ तस्य देहतः. पुत्रिकायां कृतायां तु यदि पुत्रोऽनुजायते समस्त
तत्र विभागः स्यात् ज्येष्ठता नास्ति हि स्त्रियः अपुत्रायामृतायां तु पुत्रिकायां कथञ्चन धनं तत्पुत्रिका भर्ता हरैतैवा विचारयन् 131st to 135th श्लोका of 9th अध्याय मनुस्मृति अकृता वा कृता वापि यं विन्देत् सदृशात् सुतम् पौत्री मातामहस्तेन दद्यात् पिण्डं हरेद्धनम् पुत्रेण लोकान् जयति पौत्रेणानन्त्यमश्नुते अथ पुत्रस्य पौत्रेण भद्नस्याप्नोति विष्टपम् पुन्नामो नरकाद्यस्मात् त्रायते पितरं सुतः तस्मात् पुत्र इति प्रोक्तः स्वयमेव स्वयंभुवा पौत्रदौहित्रयोर्लोके विशेषो नोपपद्यते दौहित्रोऽपि ह्यमुत्रैनं सन्तारयति पौत्रवत् मातुः प्रथमतः पिण्डं निर्वपेत् पुत्रिका सुतः द्वितीयं तु पितुस्तस्याः तृतीयं तत्पितुः पितुः 136 to 148 श्लोका of 9th अध्याय मनुस्मृति उपपन्नो गुणैः सर्वैः पुत्रो यस्य तु दत्रिमः स हरेतैव तद्रिक्थं सम्प्राप्तोऽप्यन्यगोत्रतः गोत्ररिक्थे जनयितुः न हरेद्दत्रिमः क्वचित् गोत्ररिक्थानुगः पिण्डो व्यपैति ददतः स्वधाम् अनियुक्तासुतश्चैव पुत्रिण्याप्तश्च देवरात् उभौ तौ नार्हतो भागम् जारजातककामजौ नियुक्तायामपि पुमान् नार्याञ्जातो विधानतः नैवार्हः पैतृकं रिक्थम् पतितोत्पादितो हि सः हरे तत्र नियुक्तायां जातः पुत्रो यथौरसः क्षेत्रिकस्य तु तद्बीजं धर्मतः प्रसवश्च सः 141st to 145th श्लोका of 9th अध्याय मनुस्मृति धनं यो बिभ्रूयाद् भ्रातुः मृतस्य स्त्रियमेव च सोपत्यं भ्रातुरुत्पाद्य दद्यात् तस्यैव तद्धनं यानि युक्तान्यतः पुत्रं देवराद्वाप्यवाप्नुयात् तं कामजमरित्थीयं वृथोत्पन्नं प्रचक्षते एतद्विधानं विज्ञेयं विभागस्यैकयोनिषु बह्वीषु चैकजातानां नानास्त्रीषु निबोधत ब्राह्मणस्यानुपूर्व्येण चतस्रस्तु यदि स्त्रियः तासां पुत्रेषु जातेषु विभागेयं विधिः स्मृतः कीनाशो गोवृषो यानम् अलङ्कारश्च वेश्म च विप्रस्यौद्धारिकं देयं एकांशश्च प्रधानतः 146 to 150 श्लोका of 9th अध्याय मनुस्मृति त्रैंशं दायाद्धरेद्विप्रो द्वावंशो क्षत्रिया सुतः वैश्याजः सार्धमेवांशम् अंशं शूद्रासुतो हरेत् सर्वं वा रिक्थजातं तद् दशधा परिकल्प्य च धर्म्यं विभागं कुर्वीत विधिनानेन धर्मवित्
चतुरोंशां हरेद्विप्रः त्रीनंशान् क्षत्रियासुतः वैश्यापुत्रो हरेद्व्यंशम् अंशं शूद्रासुतो हरेत् यद्यपि स्यात्तु सत्पुत्रोऽपि असत्पुत्रोऽपि वा भवेत् नाधिकं दशमाद्दद्यात् शूद्रापुत्राय धर्मतः ब्राह्मणक्षत्रियविषां शूद्रापुत्रो न रिक्थभाक् यदेवास्य पिता दद्यात् तदेवास्य धनं भवेत् 151st to 155th श्लोक of 9th अध्याय मनुस्मृति समवर्णासु ये जाताः सर्वे पुत्रा द्विजन्मनाम् उद्धारं ज्यायसे दत्त्वा भजेरन्नितरे समम् शूद्रस्य तु सवर्णैव नान्या भार्या विधीयते तस्यां जाता समां शास्युः यदि पुत्रशतं भवेत् पुत्रान् 12 यानाः नृणां स्वायम्भुवो मनुः तेषां षड्बन्धुदायादाः षडदायादबान्धवाः औरसः क्षेत्रजश्चैव दत्तः कृत्रिम एव च गूढोत्पन्नोपविद्धश्च दायादा बान्धवाश्च षट् कानीनश्च सहोढश्च क्रीतः पौनर्भवस्तथा स्वयं दत्तश्च शौद्रश्च षडदायादबान्धवाः 156 to 160th श्लोक of 9th अध्याय मनुस्मृति यादृशं फलमाप्नोति कुप्लवैः सन्तरञ्जलम् तादृशं फलमाप्नोति कुपुत्रैः सन्तरंस्तमः यद्येकरिक्थिनौ स्याताम् औरसक्षेत्रजौ सुतौ यस्य यत्पैतृकं रिक्थम् स तद्गृहीतनेतरः एक एवौरसः पुत्रः पित्र्यस्य वसुनः प्रभुः शेषाणामानृशं स्यार्थं प्रदद्यात्तु प्रजीवनम् षष्ठं तु क्षेत्रजस्यांशं प्रदद्यात् पैतृकाद्धनात् औरसो विभजन् दायम् पित्र्यं पञ्चममेव वा औरसक्षेत्रजौ पुत्रौ पितृरिक्थस्य भागिनौ दशापरे तु क्रमशो गोत्ररिक्थांशभागिनः 161st to 165th श्लोक of 9th अध्याय मनुस्मृति स्वक्षेत्रे संस्कृतायान्तु स्वयमुत्पादयेद्धियं तमौरसं विजानीयात् पुत्रं प्रथमकल्पितं यस्तल्पजः प्रमीतस्य क्लीबस्य व्याधितस्य वा स्वधर्मेण नियुक्तायां स पुत्रः क्षेत्रजः स्मृतः माता पिता वा दद्यातां यमद्भिः पुत्रमापदि सदृशं प्रीतिसंयुक्तं सज्ञेयो दत्रिमस्सुतः सदृशं तु प्रकुर्याद्यं गुणदोषविचक्षणं पुत्रं पुत्रगुणैर्युक्तं स विज्ञेयश्च कृत्रिमः उत्पद्यते गृहे यस्य न च ज्ञायेत कस्य सः स गृहे गूढ उत्पन्नः तस्य स्याद्यस्य तल्पजः 166 to 170th श्लोक of 9th अध्याय मनुस्मृति माता पितृभ्यामुत्सृष्टं तयोरन्यतरेण वा यं पुत्रं परिगृह्णीयात् अपविद्धः स उच्यते
पितृवेश्मनि कन्या तु यं पुत्रं जनयेद्रहः तङ्कानीनं वरेन्नाम्ना वोढुः कन्यासमुद्भवम् या गर्भिणी संस्क्रियते ज्ञाताऽज्ञातापि वा सती वोढुः स गर्भो भवति स होढ इति चोच्यते क्रीणीयाद्यस्त्वपत्यार्थं माता पित्रोर्यमन्तिकात् सकृतकः सुतस्तस्य सदृशोऽपि वा या पत्या वा परित्यक्ता विधवा वा स्वयेच्छया उत्पादयेत् पुनर्भूत्वा स पौनर्भव उच्यते 171st to 175th श्लोका of 9th अध्याय मनुस्मृति सा चेदक्षतयोनिः स्यात् गतप्रत्यागतापि वा पौनर्भवेन भर्त्रा सा पुनः संस्कारमर्हति माता पितृविहीनो यः त्यक्तो वा स्यादकारणात् आत्मानं स्पर्शयेद्यस्मै स्वयं दत्तस्तु सस्मृतः यं ब्राह्मणस्तु शूद्रायां कामादुत्पादयेत्सुतं स पारयन्नेव शवः तस्मात् पारशवः स्मृतः दास्यां वा दासदास्यां वा यः शूद्रस्य सुतो भवेत् सोऽनुज्ञातो हरेदंशम् इति धर्मो व्यवस्थितः क्षेत्रजादीन् सुतानेतान् एकादश यथोदितान् पुत्रप्रतिनिधीनाहुः क्रियालोपान् मनीषिणः 176 to 180th श्लोक of 9th अध्याय मनुस्मृति य एतेभिहिताः पुत्राः प्रसङ्गादन्यबीजजाः यस्य ते बीजतो जाताः तस्य ते नेतरस्य तु भ्रातॄणाम् एकजातानाम् एकश्चेत् पुत्रवान् भवेत् सर्वांस्तांस्तेन पुत्रेण पुत्रिणो मनुरब्रवीत् सर्वासामेकपत्नीनाम् एका चेत् पुत्रिणी भवेत् सर्वास्तास्तेन पुत्रेण प्राह पुत्रवतीर्मनुः श्रेयसो लाभे पापीयान् रिक्थमर्हति बहवश्चेत्तु सदृशाः सर्वे रिक्थस्य भागिनः न भ्रातरो न पितरः पुत्रा रिक्थहराः पितुः पिता हरेद पुत्रस्य रिक्थं भ्रातर एव च 181st to 185th श्लोका of 9th अध्याय मनुस्मृति त्रयाणामुदकं कार्यं त्रिषु पिण्डः प्रवर्तते चतुर्थः सम्प्रदातैषां पंचमो नोपपद्यते असुतास्तु पितुः पत्न्यः समानांशाः प्रकीर्तिताः पितामह्यश्च ताः सर्वा मातृकल्पाः प्रकीर्तिताः अनन्तरस्य पिण्डाद्यः तस्य धनं भवेत् अत ऊर्ध्वं सकुल्यः स्यात् आचार्यः शिष्य एव वा हरेरनृत्विजो वापि न्यायवृत्ताश्च या स्त्रियः सर्वेषामप्यभावे तु ब्राह्मणारिक्थभागिनः त्रैविद्याशुचयो दान्ताः तथा धर्मो न हीयते अहार्यं ब्राह्मणद्रव्यं राज्ञा नित्यमिति स्थितिः इतरेषां तु वर्णानां सर्वाभावे हरेन्द्रुपः संस्थितस्यानपत्यस्य
सगोत्रात् पुत्रमाहरेत् तत्र यदृक्थजातं स्यात् तत्तस्मिन् प्रतिपादयेत्. 186 to 190th श्लोका of 9th अध्याय मनुस्मृति. द्वौ तु यौ विवदेयाताम् द्वाभ्यां जातौ स्त्रिया धने तयोर्यद्यस्य पित्र्यं स्यात् तत्स गृह्णीत नेतरः. जनन्यां संस्थितायां तु समं सर्वे सहोदराः भजेरन्मातृकं रिक्थं भगिन्यश्च सनाभयः. यास्तासां स्युर्दुहितरः तासामपि यथार्हतः माता मह्यां धनात् किञ्चित् प्रदेयं प्रीतिपूर्वकम्. अध्यज्ञध्यावाहनिकं दत्तं च प्रीतिकर्मणि भ्रातृमातृपितृप्राप्तं षड्विधं स्त्रीधनं स्मृतम्. अन्वाधेयं च यद्दत्तं पत्या प्रीतेन चैव यत् पत्यो जीवति वृत्तायाः प्रजायास्तद्धनं भवेत्. 191st to 195th श्लोका of 9th अध्याय मनुस्मृति. ब्राह्मदैवाश गान्धर्व प्राजापत्येषु यद्वसु अप्रजायामतीतायां भर्तुरेव तदिष्यते. यत्त्वस्यास्याद्धनं दत्तं विवाहेष्वासुरादिषु अप्रजायामतीतायां मातापित्रोस्तदिष्यते. स्त्रियां तु यद्भवेद्वित्तं पित्रा दत्तं कथञ्चन ब्राह्मणी तद्धरेत् कन्या तदपत्यस्य वा भवेत्. न निर्हारं स्त्रियः कुर्युः कुटुम्बाद् बहुमध्यगात् स्वकादपि च वित्ताद्धि स्वस्य भर्तुरनाज्ञया. पत्यो जीवति यस्त्रीभिः अलङ्कारो धृतो भवेत् न तं भजेरन्दायादा भजमानाः पतन्ति ते. 196 to 200 श्लोका of 9th अध्याय मनुस्मृति. अनंशौ क्लीबपतितौ जात्यन्धबधिरौ तथा उन्मत्तजडमूकाश्च ये च केचिन्निरिन्द्रियाः सर्वेषामपि तु न्याय्यं दातुं शक्त्या मनीषिणा. ग्रासाच्छादनमत्यन्तं पतितो ह्यददद्भवेत्. यद्यर्थिता तु दारैः स्यात् क्लीबादीनां कथञ्चन तेषामुत्पन्नतन्तूनाम् अपत्यं दायमर्हति. यत्किञ्चित् पितरिप्रेते धनं ज्येष्ठोऽधिगच्छति भागो यवीयतां तत्र यदि विद्यानुपालितः. अविद्यानां तु सर्वेषाम् ईहातश्चेद्धनं भवेत्. समस्तत्र विभागः स्यात् अपित्र्य इति धारणा. 201st to 205th श्लोका of 9th अध्याय मनुस्मृति. विद्याधनं तु यद्यस्य तत्तस्यैव धनं भवेत्. मैत्रमौद्वाहिकं चैव माधुपर्किकमेव च. भ्रातॄणां यस्तु नेहेत धनं शक्तस्वकर्मणा स निर्भाज्यस्वकादंशात् किञ्चिद्दत्वोपजीवनम्. अनुपघ्नन् पितृद्रव्यं श्रमेण यदुपार्जितं स्वयमीहीतलब्धं तत् नाकामो दातुमर्हति. पैतृकं तु पिता द्रव्यम् अनवाप्तं यदाप्नुयात्
न तत्पुत्रैर्भजेत् सार्धम् अकामस्वयमर्जितम् विभक्ताः सह जीवन्तो विभजेरन् पुनर्यदि समस्तत्र विभागः स्यात् ज्यैष्ठ्यं तत्र न विद्यते 206 to 210 श्लोक of 9th अध्याय मनुस्मृति येषां ज्येष्ठः कनिष्ठो वा हीयेतांश प्रदानतः म्रियेतान्यतरो वापि तस्य भागो न लुप्यते सोदर्या विभजेरंस्तं समेत्य सहिताः समम् भ्रातरो ये च संसृष्टा भगिन्यश्च सनाभयः यो ज्येष्ठो विनिकुर्वीत लोभाद् भ्रातॄन् यवीयसः सोज्येष्ठः स्यादभागश्च नियन्तव्यश्च राजभिः सर्व एव विकर्मस्था नार्हन्ति भ्रातरो धनम् न चादत्वा कनिष्ठेभ्यो ज्येष्ठः कुर्वीत यौतकम् भ्रातॄणामविभक्तानां यद्युत्थानं भवेत्सः न पुत्रभागं विषमं पिता दद्यात् कथञ्चन 211 to 215 श्लोक of 9th अध्याय ऊर्ध्वं विभागाज्जातस्तु पित्र्यमेव हरेद्धनं संसृष्टास्तेन वा ये स्युः विभजेत स तैः सह अनपत्यस्य पुत्रस्य मातादायमवाप्नुयात् मातर्यपि च वृत्तायां पितुर्माता हरेद्धनं ऋणे धने च सर्वस्मिन् प्रविभक्ते यथाविधि पश्चाद्दृश्येत यत्किञ्चित् तत्सर्वं समतान्नयेत् वस्त्रं पत्रमलङ्कारं कृतान्नमुदकं स्त्रियः योगक्षेमं प्रचारं च न विभाज्यन् प्रचक्षते अयमुक्तो विभागो वः पुत्राणां च क्रियाविधिः क्रमशः क्षेत्रजादीनां द्यूतधर्मन्निबोधत 216 to 220 श्लोक of 9th अध्याय मनुस्मृति द्यूतं समाह्वयन् चैव राजा राष्ट्रान् निवारयेत् राजान्तकरणावेतौ द्वौ दोषौ पृथिवीक्षताम् प्रकाशमेतत्तास्कर्यं यद्देव न समाह्वयौ तयोर्नित्यं प्रतिघाते नृपतिर्यत्नवान् भवेत् अप्राणिभिर्यत्क्रियते तल्लोके द्यूतमुच्यते प्राणिभिः क्रियते यस्तु स विज्ञेयः समाह्वयः द्यूतं समाह्वयन् चैव यः कुर्यात् कारयेत वा तान् सर्वान् घातयेद्राजा शूद्रांश्च द्विजलिङ्गिनः कितवान् कुशीलवान् क्रूरान् पाषण्डस्थांश्च मानवान् विकर्मस्थान् शौण्डिकांश्च क्षिप्रं निर्वासयेत्पुरात् 221 to 225 श्लोक of 9th अध्याय ये ते राष्ट्रे वर्तमाना राज्ञः प्रच्छन्न तस्कराः विकर्म क्रियया नित्यं बाधन्ते भद्रिकाः प्रजाः द्यूतमेतत् पुरा कल्पे दृष्टं वैरकरं महत् तस्माद्यूतं न सेवेत हास्यार्थमपि बुद्धिमान् प्रच्छन्नं वा प्रकाशं वा तन्निषेवेत यो नरः तत्यदण्डविकल्पः स्यात् यथेष्टं नृपतेस्तथा
क्षत्रविक्षूद्रयोनिस्तु दण्डं दातुमशक्नुवन् आनृण्यं कर्मणा गच्छेत् विप्रो दद्याच्छनैः स्त्रीबालोन्मत्तवृद्धानां दरिद्राणां च रोगिणां शिफाविरलरज्ज्वाद्यैः विरदध्यानृपतिर्दमम् 226 to 230 श्लोक of 9th अध्याय मनुस्मृति। ये नियुक्तास्तु कार्येषु हन्युः कार्याणि कार्यिणां धनोष्मणा पच्यमानाः तान्निस्वान् कारयेन्नृपः कूटशासनकर्तॄंश्च प्रकृतीनां च दूषकान् स्त्रीबालब्राह्मणघ्नांश्च हन्याद्विट्सेविनस्तथा तीरितं चानुशिष्टं च यत्र क्वचन यद्भवेत् कृतं तद्धर्मतो विद्यात् न तद्भूयो निवर्तयेत् तीरितं चानुशिष्टं च यो मन्येत विकर्मणा द्विगुणं दण्डमास्थाय तत्कार्यं पुनरुद्धरेत् अमात्याः प्राड्विवाको वा यत्कुर्युः कार्यमन्यथा तत्स्वयं नृपतिः कुर्यात् तान् सहस्रं च दण्डयेत् ब्रह्महासुरापश्च स्तेयी च गुरुतल्पगः एते सर्वे पृथग्ज्ञेया महापातकिनो नराः। 231 to 235 श्लोक of 9th अध्याय मनुस्मृति। चतुर्णामपि चैतेषां प्रायश्चित्तमकुर्वतां शारीरं धनसंयुक्तं दण्डं धर्म्यं प्रकल्पयेत् गुरुतल्पे भगः कार्यः सुरापाने सुराध्वजः स्तेये च श्वपदं कार्यं ब्रह्महन्यशिराः पुमान् असम्भोज्या ह्यसंयाज्या असम्पाठ्या विवाहिनः चरेयुः पृथिवीं दीनाः सर्वधर्मबहिष्कृताः ज्ञातिसम्बन्धिभिस्त्वेते त्यक्तव्याः कृतलक्षणाः निर्दया निर्नमस्काराः तन्मनोरनुशासनं प्रायश्चित्तं तु कुर्वाणाः सर्ववर्णायथोदितं नाङ्क्या राज्ञा ललाटे स्युः दाप्यास्तुत्तमसाहसम्। 236 to 240 श्लोक of 9th अध्याय मनुस्मृति। आगसु ब्राह्मणस्यैव कार्यो मध्यमसाहसः विवास्यो वा भवेद्राष्ट्रात् स द्रव्यः सपरिच्छदः इतरे कृतवन्तस्तु पापान्येतान्यकामतः सर्वस्वहारमर्हन्ति कामतस्तु प्रवासनम् नाददीत नृपः साधुः महापातकिनो धनम् आददानस्तु तल्लोभात् तेन दोषेण लिप्यते अप्सु प्रवेश्य तं दण्डं वरुणायोपपादयेत् श्रुतवृत्तोपपन्ने वा ब्राह्मणे प्रतिपादयेत् ईशो दण्डस्य वरुणो राज्ञां दण्डधरो हि सः ईशः सर्वस्य जगतो ब्राह्मणो वेदपारगः। 241 to 245 श्लोक of 9th अध्याय मनुस्मृति। यत्र वर्जयते राजा पापकृद्भ्यो धनागमम् तत्र कालेन जायन्ते मानवा दीर्घजीविनः निष्पद्यन्ते च सस्यानि
यथोक्तानि विषां पृथक् बालाश्च न प्रमीयन्ते विकृतं न च जायते ब्राह्मणान् बाधमानन्तु कामादवरवर्णजम् हन्याच्चित्रैर्वधोपायैः उद्वेजनकरैर्नृपः यावानवध्यस्य वधे तावान्वध्यस्य मोक्षणे अधर्मो नृपतेर्दृष्टो धर्मस्तु विनियच्छतः उदितोऽयं विस्तरशो मिथो विवदमानयोः अष्टादशसु मार्गेषु व्यवहारस्य निर्णयः 246 to 258 श्लोका of 9th अध्याय मनुस्मृति। एवं धर्म्याणि कार्याणि सम्यक् कुर्वन् महीपतिः देशानलब्धान् लिप्सेत लब्धांश्च परिपालयेत् सम्यङ् न विष्टदेशस्तु कृतदुर्गश्च शास्त्रतः कण्टकोद्धरणे नित्यम् आतिष्ठेद्यत्नमुत्तमम् रक्षणादार्यवृत्तानां कण्टकानां च शोधनात् नरेन्द्रास्त्रिदिवं यान्ति प्रजापालनतत्पराः आशासंस्तस्करान् यस्तु बलिं गृह्णाति पार्थिवः तस्य प्रक्षुभ्यते राष्ट्रं स्वर्गाच्च परिहीयते निर्भयन्तु भवेद्यस्य राष्ट्रं बाहुबलाश्रितं तस्य तद्वर्धते सत्यं सिच्यमान इव द्रुमः 251st to 255th श्लोका of 9th अध्याय मनुस्मृति। द्विविधान् तस्करान् विद्यात् परद्रव्यापहारकान् प्रकाशांश्च चारचक्षुर्महीपतिः प्रकाशवञ्चकास्तेषां नानापण्योपजीविनः प्रच्छन्नवञ्चकास्त्वेते येस्ते नाटविकादयः उत्कोचकाश्चोपधिकाः वञ्चकाः कितवास्तथा मङ्गलादेशवृत्ताश्च भद्राश्च क्षणिकैः सह असम्यक्कारिणश्चैव महामात्राश्चिकित्सकाः शिल्पोपचारयुक्ताश्च निपुणाः पण्ययोषितः एवमादीन् विजानीयात् प्रकाशाल्लोककण्टकान् निगूढचारिणश्चान्यान् अनार्यानार्यलिङ्गिनः 256 to 260 श्लोका of 9th अध्याय मनुस्मृति। तान् विदित्वा सुचरितैः गूढैस्तत्कर्मकारिभिः चारैश्चानेकसंस्थानैः प्रोत्साद्य वशमानयेत् तेषान् दोषानभिख्याप्य स्वे स्वे कर्मणि तत्त्वतः कुर्वीत शासनं राजा सम्यक् सारापराधतः न हि दण्डाद्रुते शक्यः कर्तुं पापविनिग्रहः स्तेनानां पापबुद्धीनां निभृतं चरताङ्क्षितौ सभाप्रपापूपशाला वेषमद्यान्नविक्रयाः चतुष्पथाश्चैत्यवृक्षाः समाजाः प्रेक्षणानि च जीर्णोद्यानान्यरण्यानि कारुकावेशनानि च शून्यानि चाप्यगाराणि वनान्युपवनानि च 261st to 265th श्लोका of 9th अध्याय मनुस्मृति। एवं विधान् नृपोदेशान् गुल्मैस्थावरजङ्गमैः तस्करप्रतिषेधार्थं
चारैश्चाप्यनुचारयेत् तत्सहायैरनुगतैः नानाकर्मप्रवेदिभिः विद्यादुत्सादयेच्चैव निपुणैः पूर्वतस्करैः भक्ष्यभोज्योपदेशैश्च ब्राह्मणानां च दर्शनैः शौर्यकर्मापदेशैश्च कुर्युस्तेषां समागमम् ये तत्र नोपसर्पेयुः मूलप्रणिहिताश्च ये तान् प्रसह्य नृपो हन्यात् समित्रज्ञातिबान्धवान् न होढेन विना चौरम् घातयेद्धार्मिको नृपः सहोढं सोपकरणं घातयेदविचारयन् 266 to 270 श्लोक of 9th अध्याय मनुस्मृति ग्रामेष्वपि च ये केचित् चौराणां भक्तदायकाः भाण्डावकाशदाश्चैव सर्वांस्तानपि घातयेत् राष्ट्रेषु रक्षाधिकृतान् सामन्तांश्चैव चोदितान् अभ्याघातेषु मध्यस्थान् शिष्याच्चौरानिवद्रुतम् यश्चापि धर्मसमयात् प्रच्युतो धर्मजीवनः दण्डेनैव तमप्योष्येत् स्वकाद्धर्माद्धिविच्युतम् ग्रामघाते हिताभङ्गे पथिमोषाभिदर्शने शक्तितो नाभिधावन्तो निर्वास्याः सपरिच्छदाः राज्ञः कोशापहर्तॄंश्च प्रतिकूलेषु च स्थितान् घातयेद्विविधैर्दण्डैः अरीणाञ्चोपजातकान् 271 to 275 श्लोक of 9th अध्याय मनुस्मृति सन्धिं छित्त्वा तु ये चौर्यं रात्रौ कुर्वन्ति तस्कराः तेषां छित्त्वा नृपो हस्तौ तीक्ष्णे शूले निवेशयेत् अङ्गुलीर्ग्रन्थिभेदस्य छेदयेत् प्रथमे ग्रहे द्वितीये हस्तचरणौ तृतीये वधमर्हति अग्निदान् भक्तदांश्चैव तथा शस्त्रावकाशदान् सन्निधातॄंश्च दोषस्य हन्याच्चौरमिवेश्वरः तडागभेदकं हन्यात् अप्सु शुद्धवधेन वा यद्वापि प्रतिसंस्कुर्यात् दाप्यस्तुत्तमसाहसम् कोष्ठागारायुधागार देवतागारभेदकान् हस्त्यश्वरथहर्तॄंश्च हन्यादेवा विचारयन् 276 to 280 श्लोक of 9th अध्याय मनुस्मृति यस्तु पूर्वनिविष्टस्य तडागस्योदकं हरेत् आगमं वाप्यपां विद्यात् सदाप्यः पूर्वसाहसम् समुत्सृजेद्राजमार्गे यस्त्वमेध्यमनापदि सद्वो कार्षापणो दद्यात् अमेध्यं चाशु शोधयेत् आपद्गतोऽथवा वृद्धा गर्भिणी बाल एव वा परिभाषणमर्हन्ति तच्च शोध्यमिति स्थितिः चिकित्सकानां सर्वेषां मिथ्या प्रचरतान्दमः अमानुषेषु प्रथमो मानुषेषु तु मध्यमः संक्रमध्वज यष्टीनां प्रतिमानां च भेदकः प्रतिकुर्याच्च तत्सर्वं पञ्चदद्याच्छतानि च अदूषितानां द्रव्याणां दूषणे भेदने तथा मणीनामपवेधे च दण्डः प्रथमसाहसः समैर्हि विषमं यस्तु
चरेद्वैमूल्यतोऽपि वा समाप्नुयाद्दमं पूर्वं नरो मध्यममेव वा बन्धनानि च सर्वाणि राजा मार्गे निवेशयेत् दुःखिता यत्र दृश्येरन् विकृताः पापकारिणः प्राकारस्य च भेत्तारम् परिखाणां च पूरकम् द्वाराणां चैव भङ्क्तारम् क्षिप्रमेव प्रवासयेत् अभिचारेषु सर्वेषु कर्तव्योद्विषतो दमः मूलकर्मणि चानाप्तेः कृत्यासु विविधासु च 281st to 290th shloka of 9th adhyaya Manusmriti. अबीजविक्रयी चैव बीजोत्कृष्टं तथैव च मर्यादाभेदकश्चैव विकृतं प्राप्नुयाद्वधम् सर्वकण्टकपापिष्ठ हेमकारन्तु पार्थिवः प्रवर्तमानमन्याये छेदयेल्लवचक्षुरैः सीताद्रव्यापहरणे शस्त्राणामौषधस्य च कालमासाद्य कार्यं च राजा दण्डं प्रकल्पयेत् स्वाम्यमात्यौ पुरं राष्ट्रं कोशदण्डौ सुहृत्तथा सप्त प्रकृतयो ह्येताः सप्ताङ्गं राज्यमुच्यते सप्तानां प्रकृतीनां तु राज्यस्यासां यथाक्रमम् पूर्वं पूर्वं गुरुतरं जानीयाद्व्यसनं महत् सप्ताङ्गस्येह राज्यस्य विष्टब्धस्य त्रिदण्डवत् अन्योन्यगुणवैशेष्यान् न किञ्चिदतिरिच्यते तेषु तेषु तु कृत्येषु तत्तदङ्गं विशिष्यते येन यत्साध्यते कार्यं तत्तस्मिन् श्रेष्ठमुच्यते चारेणोत्साहयोगेन क्रिययैव च कर्मणां स्वशक्तिं परशक्तिं च नित्यं विद्यात्महीपतिः पीडनानि च सर्वाणि व्यसनानि तथैव च आरभेत ततः कार्यं सञ्चिन्त्य गुरुलाघवम् आरभेतैव कर्माणि श्रान्तः श्रान्तः पुनः पुनः कर्माण्यारभमाणैः पुरुषं श्रीर्निषेवते 291st to 300th shloka of 9th adhyaya Manusmriti. कृतं त्रैतायुगं चैव द्वापरं कलिरेव च राज्ञो वृत्तानि सर्वाणि राजा हि युगमुच्यते कलिः प्रसुप्तो भवति स जाग्रद्वापरं युगम् कर्म स्वभ्युद्यतस्त्रेता विचरन्स्तु कृतं युगम् इन्द्रस्यार्कस्य वायोश्च यमस्य वरुणस्य च चन्द्रस्याग्नेश्च पृथिव्याश्च तेजो वृत्तं नृपश्चरेत् वार्षिकांश्चतुरो मासान् यथेन्द्रोऽभिप्रवर्षति तथाभिवर्षेत् स्वं राष्ट्रं कामैरिन्द्रव्रतं चरन् अष्टो मासान्यथादित्यः तोयं हरति रश्मिभिः तथा हरेत्करं राष्ट्रात् नित्यमर्कव्रतं हि तत् प्रविश्य सर्वभूतानि यथा चरति मारुतः तथा चारैः प्रवेष्टव्यं
व्रतमेतद्धि मारुतम् यथा यमः प्रियद्वेष्यौ प्राप्ते काले नियच्छति तथा राज्ञा नियन्तव्या प्रजास्तद्धियमव्रतम् वरुणेन यथा पाशैः बद्ध एवाभिदृश्यते तथा पापान्नि गृह्णीयात् व्रतमेतद्धि वारुणम् परिपूर्णं यथा चन्द्रम् दृष्ट्वा हृष्यन्ति मानवाः तथा प्रकृतयो यस्मिन् स चान्द्रव्रतिको नृपः प्रतापयुक्तस्तेजस्वी नित्यं स्यात् पापकर्मसु दुष्टसामन्तहिंस्रश्च तदाज्ञेयं व्रतं स्मृतम् 301st to 310th shloka of 9th adhyaya Manusmriti. यथा सर्वाणि भूतानि धराधारयते समम् तथा सर्वाणि भूतानि बिभ्रतः पार्थिवं व्रतम् एतैरुपायैरन्यैश्च युक्तो नित्यमतन्द्रितः स्तेनान् राजा निगृह्णीयात् स्वराष्ट्रे पर एव च परमप्यापदं प्राप्तो ब्राह्मणान्न प्रकोपयेत् ते ह्येनं कुपिता हन्युः सद्यः सबलवाहनम् यैः कृतः सर्वभक्ष्योऽग्निः अपेयश्च महोदधिः क्षयी चाप्ययितः सोमः को न नश्येत् प्रकोप्यतान् लोकानन्यान् सृजेयुर्ये लोकपालांश्च कोपिताः देवान् कुर्युरदेवांश्च कः क्षिण्वन्तान् समृध्नुयात् यानुपाश्रित्य तिष्ठन्ति लोकादेवांश्च सर्वदा ब्रह्म चैव धनं येषां को हिंस्यात्तान् जिजीविषुः अविद्वांश्चैव विद्वांश्च ब्राह्मणो दैवतं महत् प्रणीताश्च प्रणीतश्च यथाग्निर्दैवतं महत् श्मशानेष्वपि तेजस्वी पावको नैव दृश्यति हूयमानश्च यज्ञेषु भूय एवाभिवर्धते एवं यद्यप्यनिष्टेषु वर्तन्ते सर्वकर्मसु सर्वथा ब्राह्मणाः पूज्याः परमं दैवतं हि तत् क्षत्रस्याति प्रवृद्धस्य ब्राह्मणान् प्रति सर्वशः ब्रह्मैव सन्नियन्तृ स्यात् क्षत्रं हि ब्रह्म संभवम् 311th to 320th shloka of 9th adhyaya Manusmriti. अद्भ्योऽग्निर्ब्रह्मतः क्षत्रम् अशनो लोहमुत्थितम् तेषां सर्वत्र गं तेजः स्वासु योनिषु शाम्यति नाब्रह्म क्षत्रमृघ्नोति नाक्षत्रं ब्रह्म वर्धते ब्रह्म क्षत्रं च सम्पृक्तम् इह चामुत्र वर्धते दत्त्वा धनं तु विप्रेभ्यः सर्वदण्डसमुत्थितम् पुत्रे राज्यं समासृज्य कुर्वीत प्रायणं रणे एवं चरन् सदा युक्तो राजधर्मेषु पार्थिवः हितेषु चैव लोकस्य स
सर्वान् भृत्यान् नियोजयेत् एषोऽखिलः कर्मविधिः उक्तो राज्ञः सनातनः इमं कर्मविधिं विद्यात् क्रमशो वैश्यशूद्रयोः वैश्यस्तु कृतसंस्कारः कृत्वा दारपरिग्रहं वार्तायां नित्ययुक्तः स्यात् पशूनां चैव रक्षणे प्रजापतिर्हि वैश्याय सृष्ट्वा परिददे पशून् ब्राह्मणाय च राज्ञे च सर्वाः परिददे प्रजाः न च वैश्यस्य कामः स्यात् न रक्षेयं पशूनिति वैश्ये चेच्छति नान्येन रक्षितव्याः कथञ्चन मणिमुक्ता प्रवालानां लोहानां तान्तवस्य च गन्धानां च रसानां च विद्यादर्घबलाबलम् बीजानामुक्तिविच्च स्यात् क्षेत्रदोषगुणस्य च मानयोगं च जानीयात् तुलायोगांश्च सर्वशः सारासारं च भाण्डानां देशानां च गुणागुणान् लाभालाभं च पण्यानां पशूनां परिवर्धनम् भृत्यानां च भृतिं विद्यात् भाषाश्च विविधान् नृणां द्रव्याणां स्थानयोगांश्च क्रयविक्रयमेव च धर्मेण च द्रव्यवृद्धौ आतिष्ठेद्यत्नमुत्तमम् दद्याच्च सर्वभूतानाम् अन्नमेव प्रयत्नतः विप्राणां वेदविदुषां गृहस्थानां यशस्विनाम् शुश्रूषैव तु शूद्रस्य धर्मो नैश्रेयसः परः शुचिरुत्कृष्टशुश्रूषुः मृदुवागनहङ्कृतः ब्राह्मणाद्यश्रयो नित्यम् उत्कृष्टां जातिमश्नुते येषो नापदि वर्णानाम् उक्तः कर्मविधिः शुभः आपद्यपि हि यस्तेषां क्रमशस्तन्निबोधत। एवं मानवे धर्मशास्त्रे भृगुप्रोक्तायां संहितायां 9मोऽध्यायः सम्पूर्णः।